अथ श्री महालक्ष्मीस्तवः। श्रीनारायण उवाच। देवी त्वां स्तोतुमीक्षामि न क्षमः स्तोतुमीश्वरः। बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिर्वचनीयां च को वा निर्वक्तुमीश्वरः। स्वेच्छामयीं निराकारं भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसुःपारां किं वाहं जगदम्बिके। परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वस्याधिदेवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनं धयानां च विना मात्रा सुखं भवेत्। प्रसीद जगतां माता रक्षास्मानतिकातरान् वयं तच्चरणाम्भोजे प्रपन्ना शरणं गतः। नमः शक्तिस्वरूपायै जगन्मात्रे नमो नमः। ज्ञानदायै बुद्धिदायै सर्वदायै नमो नमः। हरिभक्तिप्रदायिन्यै मुक्तिदायै नमो नमः। सर्वज्ञायै सर्वदायै महालक्ष्म्यै नमो नमः। कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः। कुत्र माता पुत्रदोषं तं विहाय च गच्छति। स्तनन्धनेभ्यः इव मे हे मातर्देहि दर्शनं। कृपां कुरु कृपासिन्धो त्वमस्मान् भक्तवत्सले। इत्येवं कथितं वत्स पद्यायाश्च सुभावहम्। सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम्। इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन। अथ श्री धनलक्ष्मीस्तोत्रम्। श्रीधनदा उवाच। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्योवाच। ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायं मञ्जसैव धनप्रदम्। श्रीशिव उवाच। पूजयन् पार्वती वाक्य वेदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया। सचीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धधानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। शुभवास भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धन दे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामराप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सख मनोमूर्ते प्रसीद प्रणते मयि
आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमुचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्दिव्ये भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मणे ब्राह्मणे पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधि समनं सुधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वती सप्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः इति श्री धनलक्ष्मीस्तोत्रम्। अथ श्री महालक्ष्मी कवचम्। अस्य श्री महालक्ष्मी कवच मन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्री महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः 14 लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मी कंठं वैकुण्ठवासिनी स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी बाहुदो द्रविणी पातु करो हरिवराङ्गना वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता उरो नारायणी पातु जानुनी चन्द्रसोदरी इंदिरा पातु जंघे में पादो भक्त नमस्कृता नखान्ते तेजस्विनी पातु सर्वांग करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानः ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भव त्वममरेश्वरी
भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिये पद्मा एतन्नामन्त्रयं स्मरन्। नामत्रयमिदं जप्त्वा स याति परमां श्रियं। यः पठेत् स च धर्मात्मा सर्वान् कामानुवाप्नुयात्। इति श्री ब्रह्मपुराणे इन्द्रोपदिष्टं श्रीमहालक्ष्मीकवचम्। अथ श्री महालक्ष्मीस्तवः। श्रीनारायण उवाच। देवी त्वां स्तोतुमिच्छामि न क्षमा स्तोतुमीश्वरः। बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिर्वचनीयां च को वा निर्वक्तुमीश्वरः। स्वेच्छामयीं निराकारं भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसुःपारां किं वाहं जगदम्बिके। परां चतुर्णां वेदानां पारबीजं भवार्णवे। सर्वस्याधिदेवीं च सर्वासामपि सम्पदां। योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा। वेदानां वै वेदविदां जननीं वर्णयामि किं। यया विना जगत्सर्वं बीजं निष्फलं ध्रुवम्। यथा स्तनं धयानां च विना मात्रा सुखं भवेत्। प्रसीद जगतां माता रक्षास्मानतिकातरान्। वयं तच्चरणाम्भोजे प्रपन्ना शरणं गतः। नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः। ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः। हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः। सर्वज्ञाये सर्वदाये महालक्ष्म्यै नमो नमः। कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः। कुत्र माता पुत्रदोषं तं विहाय च गच्छति। स्तनन्धनेभ्यः इव मे हे मातर्देहि दर्शनं। कृपां कुरु कृपासिन्धो त्वमस्मान् भक्तवत्सले। इत्येवं कथितं वत्स पद्यायाश्च सुभावहं। सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम्। इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत्। महालक्ष्मीर्गृहं तस्य न जहाति कदाचन। अथ श्री धनलक्ष्मीस्तोत्रम्। श्रीधनदा उवाच। देवी देवमुपागम्य नीलकण्ठं मम प्रियं। कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्योवाच। ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायं मञ्जसैव धनप्रदम्। श्रीशिव उवाच। पूजयन् पार्वतीवाक्य वीदमाह महेश्वरः। उचितं जगदम्बासि तव भूतानुकम्पया। सचीतं सानुजं रामं साञ्जनेयं सहानुगं। प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धधानानां सद्यः सुलभकारकं। योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः। धनलाभो भवेदाशु नाशमेति दरिद्रता। शुभवास भवां भूत्यै भक्तिकल्पलतां शुभां। प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धन दे देवी दानशीले दयाकरे।
त्वं प्रसीद महेशाने यदर्थं प्रार्थयाम्यहं धरामराप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरं रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सख मनोमूर्ते प्रसीद प्रणते मयि आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमुचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्दिव्ये भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मणे ब्राह्मणे पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधि समनं सुधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वती सप्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद् ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः इति श्री धनलक्ष्मीस्तोत्रम्। अथ श्री महालक्ष्मी कवचम्। अस्य श्री महालक्ष्मी कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्री महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इंद्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः 14 लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मी कंठं वैकुण्ठवासिनी स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी बाहुदो द्रविणी पातु करो हरिवराङ्गना वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता उरो नारायणी पातु जानुनी चन्द्रसोदरी इंदिरा पातु जंघे में
पादौ भक्तनमस्कृता नखान्तेजस्विनी पातु सर्वाङ्गकरुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानः ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भव त्वममरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिये पद्मा एतन्नामन्त्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानुवाप्नुयात् इति श्री ब्रह्मपुराणे इन्द्रोपदिष्टं श्रीमहालक्ष्मीकवचम्। अथ श्री महालक्ष्मीस्तवः। श्रीनारायण उवाच देवी त्वां स्तोतुमीक्षामि न क्षमा स्तोतुमीश्वरः बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिर्वचनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छामयीं निराकारं भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसुःपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वस्याधिदेवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनं धयानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मानतिकातरान् वयं तत्चरणां भोजे प्रपन्ना शरणं गतः नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः सर्वज्ञाये सर्वदाये महालक्ष्म्यै नमो नमः कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति स्तनन्धनेभ्यः इव मे हे मातर्देहि दर्शनं कृपां कुरु कृपासिन्धो त्वमस्मान् भक्तवत्सले इत्येवं कथितं वत्स पद्यायाश्च शुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन। अथ श्री धनलक्ष्मीस्तोत्रम्। श्रीधनदा उवाच देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं श्रीदेव्योवाच ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायं मञ्जसैव धनप्रदम् श्रीशिव उवाच पूजयन् पार्वती वाक्य वेदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया सचीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं धनदं श्रद्धधानानां सद्यः सुलभकारकं
योगक्षेमकरं सत्यं सत्यमेव वचो मम पठन्तः पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता शुभवास भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं धन दे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं धरामराप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरं रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सख मनोमूर्ते प्रसीद प्रणते मयि आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमुचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्दिव्ये भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मणे ब्राह्मणे पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधि समनं सुधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वती सप्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः इति श्री धनलक्ष्मीस्तोत्रम्। अथ श्री महालक्ष्मी कवचम्। अस्य श्री महालक्ष्मी कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्री महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इंद्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः 14 लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मी कंठं वैकुण्ठवासिनी स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी
बाहुद्वौ द्रविणी पातु करो हरिवराङ्गना, वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी, कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका, कटिं च पातु वाराही शक्तिनी देवदेवता, उरो नारायणी पातु जानुनी चन्द्रसोदरी, इंदिरा पातु जङ्घे मे पादौ भक्त नमस्कृता, नखान्ते तेजस्विनी पातु सर्वांग करुणामयी, ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः, ये पठन्ति महात्मानः ते च धन्या जगत्त्रये, कवचेनावृताङ्गानां जनानां जयदा सदा, मातेव सर्वसुखदा भव त्वमरेश्वरी, भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं, लक्ष्मीर्हरिप्रिये पद्मा एतन्नामन्त्रयं स्मरन्, नामत्रयमिदं जप्त्वा स याति परमां श्रियं, यः पठेत् स च धर्मात्मा सर्वान् कामानुवाप्नुयात्। इति श्री ब्रह्मपुराणे इन्द्रोपदिष्टं श्रीमहालक्ष्मी कवचम्। अथ श्री महालक्ष्मीस्तवः। श्रीनारायण उवाच। देवी त्वां स्तोतुमीक्षामि न क्षमः स्तोतुमीश्वरः, बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीम्, अत्यनिर्वचनीयां च को वा निर्वक्तुमीश्वरः, स्वेच्छामयीं निराकारं भक्तानुग्रहविग्रहां, स्तौमि वाङ्गनसुःपारां किं वाहं जगदम्बिके, परां चतुर्णां वेदानां पारबीजं भवार्णवे, सर्वस्याधिदेवीं च सर्वासामपि सम्पदां, योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा, वेदानां वै वेदविदां जननीं वर्णयामि किं, यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं, यथा स्तनं धयानां च विना मात्रा सुखं भवेत्, प्रसीद जगतां माता रक्षास्मानतिकातरान्, वयं तच्चरणाम्भोजे प्रपन्ना शरणं गतः, नमः शक्तिस्वरूपायै जगन्मात्रे नमो नमः, ज्ञानदायै बुद्धिदायै सर्वदायै नमो नमः, हरिभक्तिप्रदायिन्यै मुक्तिदायै नमो नमः, सर्वज्ञायै सर्वदायै महालक्ष्म्यै नमो नमः, कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः, कुत्र माता पुत्रदोषं तं विहाय च गच्छति, स्तनन्धनेभ्यः इव मे हे मातर्देहि दर्शनं, कृपां कुरु कृपासिन्धो त्वमस्मान् भक्तवत्सले, इत्येवं कथितं वत्स पद्यायाश्च सुभावहं, सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम्, इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत्, महालक्ष्मीर्गृहं तस्य न जहाति कदाचन। अथ श्री धनलक्ष्मीस्तोत्रम्। श्रीधनदा उवाच। देवी देवमुपागम्य नीलकण्ठं मम प्रियं, कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्योवाच। ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां, दरिद्रदलनोपायं मञ्जसैव धनप्रदम्। श्रीशिव उवाच।
पूजयन् पार्वती वाक्य इदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं धनदं श्रद्धधानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम पठन्तः पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता शुभवास भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं धन दे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं धरामराप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरं रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सख मनोमूर्ते प्रसीद प्रणते मयि आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमुचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्दिव्ये भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मणे ब्राह्मणे पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधि समनं सुधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वती सप्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः इति श्री धनलक्ष्मीस्तोत्रम्। अथ श्री महालक्ष्मी कवचम्। अस्य श्री महालक्ष्मी कवच मन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्री महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः 14 लोकेषु रहस्यं ब्रह्मणोदितं
ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मी कंठं वैकुण्ठवासिनी स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी बाहुदो द्रविणी पातु करो हरिवराङ्गना वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता उरो नारायणी पातु जानुनी चन्द्रसोदरी इंदिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान्ते तेजस्विनी पातु सर्वाङ्गकरुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानः ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भव त्वममरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिये पद्मा एतन्नामन्त्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानुवाप्नुयात्। इति श्री ब्रह्मपुराणे इन्द्रोपदिष्टं श्रीमहालक्ष्मी कवचम्। अथ श्री महालक्ष्मीस्तवः। श्रीनारायण उवाच देवी त्वां स्तोतुमीक्षामि न क्षमा स्तोतुमीश्वरः बुद्धिरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिर्वचनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छामयीं निराकारं भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसुःपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वस्याधिदेवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनं धयानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मानतिकातरान् वयं तच्चरणाम्भोजे प्रपन्ना शरणं गतः नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः सर्वज्ञाये सर्वदाये महालक्ष्म्यै नमो नमः कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति स्तनन्धनेभ्यः इव मे हे मातर्देहि दर्शनं कृपां कुरु कृपासिन्धो त्वमस्मान् भक्तवत्सले इत्येवं कथितं वत्स पद्यायाश्च सुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन। अथ श्री धनलक्ष्मीस्तोत्रम्। श्रीधनदा उवाच
देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्युवाच ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायं मञ्जसैव धनप्रदम्। श्रीशिव उवाच पूजयन् पार्वतीवाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया सचितं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमम्। धनदं श्रद्धधानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। शुभवास भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धन दे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामराप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सख मनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धिसर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमुचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्दिव्ये भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मणे ब्राह्मणे पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधि समनं सुधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वती सप्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। इति श्री धनलक्ष्मीस्तोत्रम्। अथ श्री महालक्ष्मी कवचम्। अस्य श्री महालक्ष्मी कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्री महालक्ष्मी प्रीत्यर्थं जपे विनियोगः।
इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मी कंठं वैकुण्ठवासिनी स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी बाहुदो द्रविणी पातु करो हरिवराङ्गना वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता उरो नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान्तेजस्विनी पातु सर्वाङ्गकरुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानः ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भव त्वममरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिये पद्मा एतन्नामन्त्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानुवाप्नुयात्। इति श्री ब्रह्मपुराणे इन्द्रोपदिष्टं श्रीमहालक्ष्मी कवचम्। अथ श्री महालक्ष्मीस्तवः। श्रीनारायण उवाच देवी त्वां स्तोतुमीक्षामि न क्षमा स्तोतुमीश्वरः बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिर्वचनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छामयीं निराकारं भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसुःपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वस्याधिदेवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनं धयानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मानतिकातरान् वयं तत्चरणाम्भोजे प्रपन्ना शरणं गतः नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः हरिभक्तिप्रदायिन्ये मुक्तिदाये नमो नमः सर्वज्ञाये सर्वदाये महालक्ष्म्यै नमो नमः कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति स्तनन्धनेभ्यः इव मे हे मातर्देहि दर्शनं कृपां कुरु कृपासिन्धो त्वमस्मान् भक्तवत्सले
इत्येवं कथितं वत्स पद्यायाश्च शुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन। अथ श्री धनलक्ष्मीस्तोत्रम्। श्रीधनदा उवाच देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्योवाच ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायं मञ्जसैव धनप्रदम्। श्रीशिव उवाच पूजयन् पार्वती वाक्य वेदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया सचितं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धधानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। शुभवास भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धन दे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामराप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सख मनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमुचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्दिव्ये भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मणे ब्राह्मणे पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधि समनं सुधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वती सप्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च
भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। इति श्री धनलक्ष्मीस्तोत्रम्। अथ श्री महालक्ष्मी कवचम्। अस्य श्री महालक्ष्मी कवच मन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्री महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः 14 लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मी कंठं वैकुण्ठवासिनी स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी बाहुदो द्रविणी पातु करो हरिवराङ्गना वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता उरो नारायणी पातु जानुनी चन्द्रसोदरी इंदिरा पातु जङ्घे मे पादो भक्तनमस्कृता नखान्ते तेजस्विनी पातु सर्वाङ्गकरुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानः ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भव त्वमरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिये पद्मा एतन्नामन्त्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानुवाप्नुयात्। इति श्री ब्रह्मपुराणे इन्द्रोपदिष्टं श्री महालक्ष्मी कवचम्। अथ श्री महालक्ष्मीस्तवः। श्रीनारायण उवाच देवी त्वां स्तोतुमीक्षामि न क्षमः स्तोतुमीश्वरः बुद्धिरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिर्वचनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छामयीं निराकारं भक्तानुग्रहविग्रहां स्तौमि वाङ्गनसुःपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वस्याधिदेवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वं बीजं निष्फलं ध्रुवं यथा स्तनं धयानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मानतिकातरान् वयं तच्चरणाम्भोजे प्रपन्ना शरणं गतः नमः शक्तिस्वरूपाय जगन्मात्रे नमो नमः ज्ञानदाये बुद्धिदाये सर्वदाये नमो नमः हरिभक्तिप्रदायिन्ये
मुक्तिदायै नमो नमः। सर्वज्ञायै सर्वदायै महालक्ष्म्यै नमो नमः। कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः। कुत्र माता पुत्रदोषं तं विहाय च गच्छति। स्तनन्धनेभ्यः इव मे हे मातर्देहि दर्शनं। कृपां कुरु कृपासिन्धो त्वमस्मान् भक्तवत्सले। इत्येवं कथितं वत्स पद्यायाश्च शुभावहं। सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम्। इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन। अथ श्री धनलक्ष्मीस्तोत्रम्। श्रीधनदा उवाच देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्योवाच ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायं मञ्जसैव धनप्रदम्। श्रीशिव उवाच पूजयन् पार्वती वाक्य वेदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धधानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। शुभवास भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धन दे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामराप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सख मनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते। समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमुचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकनैर्दिव्ये भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये। प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके। कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते। धनदे यजमानाय वरदे वरदा भव ब्रह्मणे ब्राह्मणे पूज्ये पार्वती शिवशङ्करे। स्तोत्रं दरिद्रता व्याधि
समनं सुधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वतीश प्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः इति श्री धनलक्ष्मीस्तोत्रम्। अथ श्री महालक्ष्मी कवचम्। अस्य श्री महालक्ष्मी कवच मन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्री महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मी कंठं वैकुण्ठवासिनी स्कन्धो मे जानकी पातु भुजो भार्गवनन्दिनी बाहुदो द्रविणी पातु करो हरिवराङ्गना वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता उरुनारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादो भक्तनमस्कृता नखान्तेजस्विनी पातु सर्वाङ्गकरुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानः ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भव त्वममरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिये पद्मा एतन्नामन्त्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानुवाप्नुयात् इति श्री ब्रह्मपुराणे इन्द्रोपदिष्टं श्री महालक्ष्मी कवचम्।